पिता रामः रामस्य देशः देशस्य गजाननः गजाननस्य वृक्षः वृक्षस्य देवः देवस्य रमेशः रमेशस्य हस्तः हस्तस्य विद्यालयः विद्यालयस्य सः तस्य सः रामस्य हिमालयस्य धनञ्जयस्य पर्वतस्य शाटिकायाः लतायाः शाटिकायाः उत्पीठिकायाः कपाटिकायाः देवतायाः शाटिकायाः पत्रिकायाः अध्यापिकायाः सीतायाः प्रधान अध्यापिका रमा मालायाः लेखन्याः देव्याः नद्याः कुप्याः वेण्याः देवक्याः नद्याः वाहनस्य पुस्तकस्य वाक्यस्य संस्कृतस्य कृष्णफलकस्य पुष्पस्य फलस्य जलस्य कन्दुकस्य नेत्रस्य अध्यापकस्य क्रीडकस्य नासिकायाः घटिकायाः छुरिकायाः गानस्य वृक्षस्य तस्याः कस्य अहं मम दीपस्य दूरवाण्याः हस्तघटीयाः मार्जनीयाः कर्दलीयाः शीटिकायाः कुञ्चिकायाः पाञ्चलिकायाः करदीपाः उपनेत्राः दन्तफेनकस्य पुष्पस्य कुप्याः मालायाः कंसः चषकः सुन्दरम् देशः नाम भारतम् देशस्य नाम भारतम् गजाननः वाहनं मूषकः वृक्षः अधः सर्पः निवसति भवती देवः विग्रहम् अलङ्करोतु भवती देवः विग्रहम् अलङ्करोतु भवती देवस्य विग्रहम् अलङ्करोतु भवान् रमेशः मित्रं वा सुन्दरं हस्तः भूषणं दानं विद्यालयः पुरतः क्रीडाङ्गणम् अस्ति सुन्दरं सः
सह देवस्य सह सह तस्य सह गृहं समीपे अस्ति तस्य गृहं समीपे अस्ति कौशल्या रामः माता अस्ति कौशल्या रामः माता अस्ति कौशल्या रामस्य माता अस्ति हिमालयः वैशिष्ट्यं जगत् प्रसिद्धम् अस्ति धनञ्जयः शङ्खः देवदत्तः पर्वतः पुत्री पार्वती शाटिका वर्णः नीलः शाटिकायाः वर्णः नीलः उत्पीठिका उपरि पुस्तकम् अस्ति कपाटिका अन्तः वस्त्राणि स्थापयामि वा स्थापयामि वा कपाटिकायाः अन्तः वस्त्राणि स्थापयामि वा अहं देवता स्मरणं करोमि सा शाटिका प्रक्षालनं करोति पत्रिका पठनं करणीयम् छात्राः अध्यापिका भाषणं शृण्वन्ति छात्राः अध्यापिका भाषणं शृण्वन्ति सुन्दर सीता पुत्रः लवः छात्रः प्रधान अध्यापिका समीपं गच्छति अध्यापिकायाः समीपं रमा अनुजः एषः भवान् वदतु रमा अनुजः एषः रमायाः अनुजः एषः सुन्दर माला पुष्पाणि उत्तमानि खलु मालायाः पुष्पाणि सुन्दर लेखनी नाम किम् लेखन्याः नाम किम् भक्तः देवी अनुग्रहं प्राप्तवान् भक्तः देवी अनुग्रहं प्राप्तवान् अवगच्छतु नदी तीरे गृहाणि सन्ति कूपी अन्तः किम् अस्ति वेणी वर्णः कृष्णः देवकी पति वसुदेवः नटी अभिनयं सम्यक् अस्ति वाहनं शब्दं शृणोति वा पुस्तकं पठनं शीघ्रं समापयतु वाक्यं कथनं स्पष्टं भवेत् वाक्यं कथनं स्पष्टं भवेत् स्पष्टं भवेत् वयं संस्कृतं प्रचारणं कुर्मः कृष्णफलकं मार्जनं करोमि सर्वे पुष्पं सुगन्धम् इच्छन्ति सर्वे पुष्पं सुगन्धम् इच्छन्ति
इच्छन्ति भवान् फलं त्वकं निष्कासयतु भवान् फलस्य ताकं निष्कासनं करोतु जलं दुर्व्ययः न करणीयः जलस्य जलं दुर्व्ययः न करणीयः जलस्य दुर्व्यवहारः न करणीयः बालकः कन्दुकम् अन्वेषणं करोति बालकस्य कन्दुकम् बालकः कन्दुकम् अन्वेषणं करोति बालकस्य कन्दुकम् अन्वेष्य करोति बालकः कन्दुकस्य अन्वेषणं करोति हा? भवतः नेत्रं किम् अभवत् भवत्याः नेत्रं किम् अभवत् भवतः नेत्रं किम् अभवत् भवतः नेत्रं किम् भवतः भवतः नेत्रं किम् अभवत् नेत्रे भवतः नेत्रं भवतः नेत्रं किम् अभवत् भवतः नेत्रस्य किम् अभवत् भवतः नेत्रस्य किम् अभवत् अध्यापकः निर्देशम् अनुसरतु अध्यापकस्य निर्देशम् अनुसरतु क्रीडकः वैभवं विजयाय भवति क्रीडकस्य वैभवं विजयति क्रीडकः वैभवं विजयाय भवति क्रीडकस्य वैभवं क्रीडकस्य वैभवं विजयाय भवति नासिका अधः मुखमस्ति घटी चलनं सम्यक् अस्ति घट्याः चलनं सम्यक् अस्ति छुरिका तीक्ष्णतया इतोपि वर्धनीया तीक्ष्णता इतोपि वर्धनीया गानम् आलापनं कः पाठयति गानम् आलापनं कः पाठयति गानस्य आलापनं कः पाठयति वृक्षः अधः जनः उपविशति वृक्षस्य अधः जनः उपविशति सा गृहं कुत्र अस्ति तस्य तस्य पुत्रः अस्ति कः पुस्तकम् एतत् कः कस्य पुस्तकम् एतत् अहं भाषणं कथम् अस्ति पुनः एकवारम् अभ्यासं देशः नाम भारतम् गजाननः वाहनं मूषकः गजाननस्य वाहनं मूषकः वृक्षः अधः सर्पः निवसति वृक्षस्य अधः सर्पः निवसति भवती देवः विग्रहम् अलङ्करोतु भवती देवस्य विग्रहम् अलङ्करोतु भवान् रमेशः मित्रं वा किं स्मरणे न आगच्छति सम्पूर्णं वाक्यं सर्वे वदन्तु भवान् रमेशः मित्रं वा न वदति हस्तः भूषणं दानं हस्तस्य भूषणं दानं विद्यालयः पुरतः क्रीडाङ्गणम् अस्ति विद्यालयस्य
छात्राः अध्यापिकायाः भाषणं शृण्वन्ति। सीता पुत्रः लवः सीतायाः पुत्रः लवः छात्रः प्रधान अध्यापिका समीपं गच्छति रव अनुजः एषः माला पुष्पाणि उत्तमानि खलु लेखनी नाम किम् भक्तः देवी अनुग्रहं प्राप्तवान् नदीतीरे गृहाणि सन्ति कूपी अन्तः किमस्ति वेणीवर्णः कृष्णः देवकी पति वसुदेवः नटी अभिनयं सम्यक् अस्ति वाहनं शब्दं शृणोति वा पुस्तकं पठनं शीघ्रं समापयतु पुस्तकस्य पठनं वाक्यं कथनं स्पष्टं भवेत् वयं संस्कृतं प्रचारणं कुर्मः कृष्णफलकं मार्जनं करोमि सर्वे पुष्पं सुगन्धम् इच्छन्ति पुस्तकस्य सर्वे पुष्पं सुगन्धम् इच्छन्ति भवान् फलं त्वचं निष्कासयतु जलं दुर्व्ययः न करणीयः बालकः कन्दुकम् अन्वेषणं करोति अन्वेषणं करोति। पुनः बालकः कन्दुकस्य भवान् अन्वेषणं करोति। बालकस्य बालकः कन्दुकस्य अन्वेषणं करोति। बालकस्य कन्दुकेन अन्वेषणं करोति। बालकः कन्दुकस्य अन्वेषणं करोति। बालकः कन्दुकस्य अन्वेषणं करोति भवतः नेत्रं किम् अभवत् भवतः अध्यापकः निर्देशम् अनुसरतु क्रीडकः वैभवं विजयाय भवति वैभवं विजयाय भवति नासिका अधः मुखमस्ति घटी चलनं सम्यक् अस्ति चलनं सम्यक् अस्ति। छुरिका तीक्ष्णता इतोपि वर्धनीया गानम् आलापनं कः पाठयति गानम् आलापनं कः पाठयति वृक्षः अधः जनाः उपविशन्ति सा गृहं कुत्र अस्ति कः पुस्तकम् एतत् अहं भाषणं कथमस्ति सुन्दरम् जनकः पुत्री सीता मम देशः नाम भारतम् अर्जुनः सखा कृष्णः विवेकानन्दः गुरुः रामकृष्ण परमहंसः
कर्णस्य पुत्रः सूर्यः। पुत्रः कर्ण सूर्य सूर्य कर्तः सूर्यः पुत्रः कर्ण सूर्य हाँ कर्णस्य पुत्रः सूर्यः सूर्यस्य पुत्रः एषः एवं वदति भवानपि तथा एव वदति अस्तु वित्तकोशः नाम किम् वित्तकोशस्य नाम किम्? अध्यापकः वाक्यं श्रुणोति उत्तमबालकः अध्यापकस्य वाक्यं श्रुणोति उत्तमबालकः। न वदति किमर्थम्? अस्तु पूर्णचन्द्रः सौन्दर्यं महत् सौन्दर्यं महत्। भवान् गृहं कुत्र अस्ति? भवतः गृहं अस्ति। नवनीतं कृष्णः प्रियं खाद्यं नवनीत कृष्णस्य प्रियं खाद्यं भस्म शिवः प्रसादः गणेशः अनुजः सुब्रह्मण्यः अनुजः सुब्रह्मण्यः। वर्गः अनन्तरं चायपानं भवति वर्गस्य अनन्तरं चायपानं भवति। पर्वतः नाम हिमालयः पर्वतस्य नाम हिमालयः। आपणः स्वामी कः? विद्यालयः पुरतः प्रधानमार्गः अस्ति शिवः वामतः पार्वती अस्ति मम ग्रामः पृष्ठतः वनम् अस्ति पर्वत अस्ति प्रकाशः अन्तः सः निद्राति प्रकाशः अन्तः सः निद्राति सः निद्राति सैनिकः देशः रक्षणं करोति अम्बा पुत्रः स्वापनं करोति भरतः अपेक्षया शत्रुघ्नः कनिष्ठः शत्रुघ्न कनिष्ठः। शिक्षकः विषयः उपस्थापनं करोति विषयस्य उपस्थापनं करोति। अनौपचारिक कार्यक्रमः अनन्तरं निद्रा भवति निद्रा भवति सः प्रकोष्ठः स्वच्छतां करोति पाठः आरम्भे मङ्गलश्लोकः भवति मार्गः अन्ते मन्दिरम् अस्ति वृक्षः अधः छाया भवति मण्डपः उपरि वासस्थलम् अस्ति सुन्दर महिला सुरक्षा मुख्या मुख्या मुख्य बालिका नाम श्रीमती मम अम्बा नगरं सेलम् मम अम्बा नगरं सेलम् सेलमस्ति एकं नाम मम अम्बायाः नगरं सेलम् भवती गृहं कुत्र अस्ति नदीतीरे काशीनगरमस्ति मम भगिनी पतिः शङ्करः पार्वती पतिः शिवः वीथि आरम्भे मम गृहमस्ति वीथि आरम्भे मम गृहमस्ति वीथ्याः आरम्भे छुरिका अग्रभागः तीक्ष्णः पत्रिका नाम सम्भाषण सन्देशः
पाश्चात्य संगीतम अपेक्षया भारतीय संगीतम संगीतायाः सुखदम अपेक्षा पाश्चात्य संगीतस्य अपेक्षा पाश्चात्य संगीतस्य अपेक्षया विनायक मंदिरम मैसूर मीनाक्षी मंदिरम अपेक्षया लघु विनायक मंदिरम मीनाक्षी मंदिरस्य अपेक्षया लघु गृहं पृष्ठतः उद्यानम् अस्ति गृहस्य पृष्ठतः उद्यानमस्ति राजभवनं पुरतः तडागः अस्ति राजभवनं पुरतः तडागः अस्ति तडागः अस्ति सस्यम् अधः मूलम् अस्ति शिवलिङ्गम् उपरि नागभूषणम् अस्ति वर्गस्थानं दक्षिणतः भोजनालयः अस्ति वर्गस्थानं दक्षिणतः भोजनालयः अस्ति वर्गस्थानस्य दक्षिणतः भोजनालयः अस्ति पुस्तकं लेखकः माधवः चलच्चित्रं सांविधायकः रविः ब्रह्मसूत्रं कर्ता भगवान् व्यासः व्यासः रामायणं लेखकः वाल्मीकिः पाणिनिं रुचिः मधुरः पाणियस्य रुचिः मधुरः ध्यानम् अनन्तरं शान्तिमन्त्रं पठामः किं न अवगच्छन्ति वा न अवगच्छन्ति ध्यानम् अनन्तरं शान्तिमन्त्रं पठामः चायपानम् अनन्तरं कः कालांशः कः कालांशः चायपानस्य अनन्तरं कः कालांशः किं मुखस्य वेदना भवति नास्ति तर्हि न वदति किमर्थम् किं न अवगच्छति एकवारं पुनः वदति चायपानम् अनन्तरं कः कालांशः चायस्य चायपानस्य अनन्तरं कः कालांशः सः पुष्पं चयनं करोति ईश्वरः कष्टं निवारणं करोति सुन्दर इदानीं बहुवचने पश्यतु बालकः बालकस्य बालकः बालकाः बालकानां बालकाः बालाः प्रथमगणीयाः भक्ताः शिष्याः देवाः लोकाः दृष्टाः पुत्राः जनाः राक्षसाः वैद्याः वृक्षाः विषयाः लेखाः पुरुषाः शिबिरचालकाः शिक्षिकाः छात्राः श्लोकाः वेदाः मन्त्राः वीराः सैनिकाः देशभक्ताः आचार्याः रुग्णाः प्रश्नाः धीवराः तरुणाः
पितॄणां भ्रातरः भ्रातॄणां सुंदर बालकः बालकस्य बालकाः बालकानां बालक बालिका बालिकायाः बालिकाः बालिकानां भवतः निद्रा आगच्छति अस्तु बालिकाः बालिकानां महिलाः महिलानां भगिन्यः भगिन्यानां भगिन्यः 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 भगिनीनां नद्यः नदीनां नद्यः नदीनां भगिन्यः भगिन्यानां लेखन्यः लेखन्यानां सुन्दरं गृहिण्यः गृहिण्यानां अम्बाः अम्बानां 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 लतालतानां लतानां कथाः कथानां गायिकाः गायिकानां मातरः मातॄणां मातॄणां मातरः मातॄणां कविताः कवितानां पादरक्षाः पादरक्षाणां लेखिकाः लेखिकानां रोटिकाः रोटिकानां शाटिकाः शाटिकानां कुञ्चिकाः कुञ्चिकानां पेटिकाः पेटिकानां लेखन्यः लेखन्यानां लेखनीनां लेखनीनां अङ्गुल्याः अङ्गुल्यानां हैं? अङ्गुल्या वदतु। अङ्गुल्यानां अङ्गुलीनां अङ्गुलीनां नद्यः नदीनां नदीनां अङ्गुल्याः अङ्गुलीनां अङ्गुलीनां गृहिण्यः गृहिणीनां कार्यकर्त्र्यः कार्यकर्त्रीणां गुलिकाः गुलिकानां सख्यः सख्यानां सख्यः सतीनां दूरवाण्यः दूरवाण्यां विद्यः विधिनां विधीनां विधिनां विद्यः विधिनां अध्यापिकाः अध्यापिकानां भवत्यः भवत्यानां भवत्यः भवती भवत्यो भवत्यः भवतीनां भवति भवत्या भवतीनां भवतीनां भवत्यः भवतीनां सन्न्यासिन्यः सन्न्यासीनां सन्न्यासिनीनां सन्न्यासिन्यः सन्न्यासिनीनां पिपीलिकाः पिपीलिकानां पिपीलिकानां मक्षिकाः मक्षिकानां द्रौण्यः द्रव्याणां देव्यः देव्यानां बालिकाः बालिकानां गायिकाः गायिकानां मातरः मातॄणां कविताः कवितानां कवितानां भगिन्यः भगिनीनां भगिनीनां अम्बाः अम्बानां गृहिण्यः गृहिणीनां पादरक्षाः पादरक्षाणां लेखिकाः लेखिकानां रोटिकाः रोटिकानां शाटिकाः शाटिकानां कुञ्चिकाः कुञ्चिकानां पेटिकाः पेटिकानां लेखन्यः लेखनीनां वर्णलेखन्यः वर्णलेखनीनां सूच्यः सूचीनां सूचीनां सूच्यः सूचीनां अङ्गुल्यः अङ्गुलीनां कार्यकर्त्र्यः कार्यकर्त्रीणां सख्यः सखीनां देव्यः देवीनां देवीनां अध्यापिकाः अध्यापिकानां सुन्दर भवत्यः भवतीनां मन्दिरं मन्दिरस्य मन्दिराणि मन्दिराणां नराणां फलानां मन्दिराणि पुंलिङ्गे नपुंसकलिङ्गे समानम् मन्दिराणि मन्दिराणां कार्याणि कार्याणां गीतानि गीतानां गीतानां पत्राणि पत्राणां वस्त्राणि वस्त्राणां गृहाणि गृहाणां
चित्राणि भवनानि भवनानि औषधानि औषधानां किं शब्दं न आगच्छति फलकानि फलकानां औषधानि औषधानां भवनानि भवनानां तुलसी पर्णानि तुलसीवनानां यानानि यानानां सस्यानि सस्यानां पात्राणि पत्राणां सत्कार्याणि सत्कार्याणां मित्राणि मित्राणां पद्यानि पद्यानां वाद्यानि पद्यानां वाक्यानि वाक्यानां वाच्यानि वाच्यानां चिन्तनानि चिन्तनानां धान्यानि धन्यानां लेखनानि लेखनानां वैदेशिकदर्शनानि वैदेशिकदर्शनानां शास्त्राणि शास्त्राणां पुस्तकानि पुस्तकानां अक्षराणि अक्षराणां कृष्णफलकानि कृष्णफलकानां रूप्यकाणि रूपकानां वस्त्राणि वस्त्राणां नाणकानि नाणकानां बीजानि बीजानां नक्षत्राणि नक्षत्राणां हृदयानि हृदयानां दुःख्यानि दुःख्यानां वस्त्राणि वस्त्राणां मन्दिराणि मन्दिराणां कार्याणि कार्याणां सोपानानि सपनानां चित्राणि चित्राणां व्यजनानि व्यजनानां सुन्दर यदि वदामि सः कस्य सः कस्य सा कस्याः सः कस्य एषः एतस्य सः एतस्य एषः एतस्य एषः एतस्य सुन्दरं तत् एतत् एतस्य एतस्य तस्य एतस्य एषः एतस्य एषा एतस्य एतस्याः एषा एतस्याः सा तस्य सा तस्याः एषा एतस्याः एतत् एतस्य एतस्य कः कस्य कस्य कः कस्य का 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 कस्य कस्याः कः कस्याः का कस्याः किं केवस् कस्य किं कस्य कः कस्य किं कस्य कः का कस्याः का कस्याः भवान् भवतः भवतः नाम किं भवतः भवान् भवती भवती भवत्याः भवती भवत्याः अहम् मम सुन्दरं सः कस्य सा कस्याः एषा एतस्य एषः एतस्य एतत् एतस्य एतस्य तत् तस्य तस्य सः कस्य भवान् भवतः भवती भवत्याः किं कस्य कः कस्य का कस्याः अहं मम इदानीं बहुवचने ते तेषां तासां
एतासाम एतासाम उच्चे बोलो एताहा एतासाम एतानि एतानि एत्यासाम एतानि एतासाम तस्यानि एतेषाम् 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 एतानि एतेषाम तानि एताम तेषां तानि तेषां तेषां तानि तेषां के कस्यां के केषां कः कस्य के केषां काः काशां काः काशां उच्चे वदतु काः काशां सुन्दरं भवन्तः भवत्याः भवत् भवतां भवतां भवन्तः भवतां भवन्तः भवतां ये बहुवचने सर्वे वदन्तु भवन्तः भवतां भवत्याः भवत्याः भवतीनां भवत्याः भवतीनां भवतीनां वयम् अस्माकं वयम् अस्माकं अहं मम वयम् अस्माकं पुनः एकवारं पृच्छामि ते तेषां तेषां ताः ताः तेषां तासां तासां